ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे तत्र सर्वादौ अस्माभिः द्वितीयाटौ स्वेनः इति सूत्रे व्याख्यायां कश्चन विचारः उक्तः, सः पठितः। तत्र भाष्ये ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातम् इदं विद्यात् वाक्यस्मरणयोर्ङित् इत्यत्र एतम् आतम् इति एतम् इति यः प्रयोगः कृतः तत्र कुतः एनादेशः न सम्पन्नः, यतः प्रकृते अन्वादेश इव दृश्यमानं वर्तते खलु इति चेत् तथा न, अत्र भिन्नः विषयः वर्तते। अत्र अन्वादेशः नास्ति। तत्र कारणमुक्तं पूर्वार्धस्य यच्छब्दयोगेन अनुवादत्वात् किञ्चित् कार्यं विधातुम् उपात्तस्य इत्यत्र च पूर्ववाक्ये यथा कथञ्चित् तदुपादानं विवक्षितं, नाम तस्य ग्रहणं भवेदेव, न तु इदम् एव इत्याग्रहः इति भाष्ये स्पष्टम् इति तत्र कश्चन विषयः तत्र अस्माभिः पठितः। तदनन्तरं णकारान्तेषु शब्देषु शब्दद्वयं तत्र पठितं। सुगण इति सुगाण इति गणसङ्ख्याने इति धातोः विचि क्विपि च एते शब्दाः साध्यन्ते, एतौ शब्दौ साध्येते। सुगणः, सुगाणौ, सुगाणः इत्यादीनि रूपाणि तत्र अस्माभिः दृष्टानि। तदनन्तरं तत्र मकारान्ताः शब्दाः, मकारान्तः न नकारान्ताः शब्दाः अस्माभिः पठितुम् आरब्धाः। तत्र नकारान्तेषु प्रथमः अस्माभिः शब्दः अत्र स्वीकृतः राजन् इति। तत्र प्रथमविभक्तेः एकवचने राजा इति रूपं साधितं। सम्बोधने तु तत्र कश्चन विशेषः आरब्धः, अर्थात् नलोपः तत्र सम्प्राप्तः भवति, परन्तु सः नलोपः अत्र न प्रवर्तते, तस्य निषेधः अग्रे आरभ्यते इति कारणात्। स च निषेधः नङि सम्बुद्ध्योः इति भवति। अतः नस्य लोपः न स्यात् ङौ सम्बुद्धौ च इति तत्र सूत्रस्य अर्थः दृष्टः। हे राजन् इति तत्र रूपं साधितं। ततः तत्र ङि प्रत्यये परतः किम् उदाहरणं सम्भवति एतस्मिन् विषये तत्र चर्चा क्रियमाणा आसीत्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। नस्येत्यादिना हे राजन्निति सर्वनामस्थाने च इति दीर्घस्तु न असम्बुद्धावित्युक्तेः नन्वत्र ङिग्रहणं व्यर्थं राजनीत्यत्र भत्वात् पदत्वाभावात् नलोपस्य अप्रसक्तेः इत्यत आह इति। नाम ङिग्रहणं व्यर्थमस्ति सूत्रे, यतः ङि परतः तु राजन् शब्दात् ङि प्रत्ययः यदा क्रियते इत्यर्थः, तदा तु राजन् इत्यस्य स्वादिष्टु सर्वनामस्थाने
इत्यनेन प्राप्तायाः पदसंज्ञायाः बाधः भवति। कया संज्ञया? या परा अनवकाशाच्च सा का भसंज्ञा यस्य यचिभम् इत्यस्य प्रवृत्तिः वर्तते। अतः भसंज्ञा एव नास्ति यदि, तर्हि तत्र न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्तिरपि न भवति। नैव पदसंज्ञा यदि नास्ति, भसंज्ञा तु अस्ति एव, न लोपः प्रातिपदिकान्तस्य इत्यस्मै च पदत्वं भवति अपेक्षितम्। इदानीं पदत्वस्य एव यदि बाधः जातः तर्हि कथं वा पदत्वाश्रितं कार्यं तत्र प्रवर्तेत? न खलु प्रवर्तेत। अतः किमर्थं ङीग्रहणं कर्तव्यं? नास्ति खलु प्रयोजनं, ङीग्रहणं व्यर्थं खलु इति चेत् तथा न, ङीग्रहणस्य प्रयोजनम् अस्ति। किं प्रयोजनं वर्तते तत्तु अधुना अस्माभिः अग्रे पठनीयं वर्तते। तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च 15दशः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः, अग्रिमः पाठः आरब्धो भवति। 17 इति न 16 पाठः अस्माकं क्रमे आरब्धो भवति। किं कथयति व्याख्याता अग्रे पश्यामः। कथयति ङौ तु छन्दसि इति मूले पश्यन्तु। ङौ तु छन्दस्युदाहरणं, छन्दसि अर्थात् वेदे, वेदे उदाहरणं भवति। ङि परतः तत्र न लोपनिषेधस्य उदाहरणं वेदे भवति। कथयति छन्दस्येव इत्यर्थः, नाम छन्दसि एव भवति, न तु लोके। एवं खलु। कथयति ननु छन्दस्यपि, नाम छन्दसि अपि ङौ परतः भत्वात्, नाम छन्दसि अपि ङि, नाम यन्नान्तं किमपि भविष्यति तस्मात् ङि प्रत्यये परतः ङौ परतः भत्वात्, नाम भत्वं तु भवत्येव, पदत्वाभावात् अपि च पदत्वस्यापि अभावः भवत्येव। नाम भसंज्ञायाः पदसंज्ञायाः बाधः खलु क्रियते। अतः कथं नकारस्य लोपप्रसङ्गः? तर्हि तत्र नकारस्य लोपप्रसङ्गः कथं वा स्यात्? येन तन्निषेधः अर्थवान् स्यात् इत्यतः, येन तस्य निषेधः अर्थवान् स्यात्। एवं खलु। इत्यत आह। अतः कथयति सुपाम् इति मूले पश्यन्तु। सुपां सुलुक् इति ङेर्लुक्। एवं खलु। तत्र तन्नाम इदं सूत्रं यद्यपि अस्माभिः तावता न पठितं वर्तते, परन्तु तत्र विभक्तिलोपसन्दर्भे इदं सूत्रं तत्र अस्माभिः उक्तं। शे इति वा भवतु, इति वा भवतु, नादिन्याक्रोशे पुत्रस्य तत्र वा विभक्तेः लुक् भवतु, तत्र इदं सूत्रं स्मृतं। प्रकृते तद्विषये नाम किञ्चित् उच्यमानं वर्तते। नाम अत्र ङि प्रत्ययः यः वर्तते नकारान्तात् शब्दात् वेदे, तस्य लुक् भवति। अग्रे उदाहरणमपि वक्ष्यते। परमे व्योमन् इति उदाहरणम् अग्रे वक्ष्यते। तत्र व्योमन् इति द्रष्टुं भासते यत् नकारान्तं प्रातिपदिकं किमपि इदम् अस्ति वा इति। परन्तु
सप्तमी अस्ति तत्र परमे व्योम्नि इति अर्थः, परन्तु तत्र लोपः जातः वर्तते, नाम लुक् जातः वर्तते। तादृशी अपि लुक् व्यवस्था सूत्रकारेण स्वकीये अष्टाध्यायी ग्रन्थे सुष्ठु उपनिबद्धा वर्तते, अन्वाख्याता वर्तते। अतः तस्मिन्नेव सन्दर्भे नाम एतादृशविभक्तिलुगर्थं सूत्रं तत्र सुपां सुलुकपूर्वसवर्णाच्छेयाय सुपां सुलुकपूर्वसवर्णाच्छेयाडाड्याया जालः इति तदेव कथयति। सुपाम् इति नाम तेन सुपां सुलुक् इति ङेर् लुक् मूले उक्तं खलु, नाम ङि प्रत्ययः भवति तस्य लुक् भवति। परमे व्योमन्, व्योमन् इति वस्तुतः उदाहरणं, परमे इति तु सप्तम्यन्तद्योतकं विशेषणं, तत्र छन्दसः इदम् उदाहरणं, वेदस्य इदम् उदाहरणं। सम्यक् कथयति निषेधसामर्थ्यात् प्रत्ययलक्षणम्। निषेधसामर्थ्यात् प्रत्ययलक्षणम् इत्यस्याः पङ्क्तेः विषये तु पश्चात् कथयिष्यते। तत्र कथयति पश्यन्तु। ङेः लुक् जातः, अग्रे कथयति ननु परमे व्योमन् इत्यादौ ङेर् लुकालुप्तत्वात् नाम ङि प्रत्ययः व्योमन् इति शब्दात् विहितः आसीत् यः सप्तमी विभक्तेः एकवचने। ङेर् लुकालुप्तत्वात् प्रत्ययलक्षणाभावात्, प्रत्ययलक्षणं तत्र न प्रवर्तते इति कृत्वा कथं तत्र नङि सम्बुद्ध्योः इत्यस्य प्रवृत्तिरस्ति। एवं खलु, लुकालुप्तः खलु नलुमताङ्गस्य, नलुमताङ्गस्य इति निषेधेन तत्र नङि सम्बुद्ध्योः नाम ङि प्रत्ययपरकत्वम् एव न लभ्यते। तर्हि तत्र प्राप्यमाणस्य लोपस्य तत्र निषेधं कर्तुं नङि सम्बुद्ध्योः इति कथं वा प्रवर्तेत वा न वा इति जिज्ञासा। पूर्वं तु वेदे अपि तत्र उक्तं, किमुक्तं नाम ङि प्रत्यये परतः तत्रापि सा अवस्था समाना एव खलु, नाम तत्रापि ङि प्रत्यये परतः भत्वं लभ्यते एव खलु इति चेत् तत्र उच्यते प्रकृते तु सुपां सुलुक् इत्यनेन लुग् भवति, ङि प्रत्ययः एव परतः नास्ति, अतः स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं भवत्येव। पदत्वं यदि भवति तर्हि न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रवृत्तिः भवत्येव। एवं खलु। तर्हि तत्र उच्यते लुग् यदा जातः तर्हि तत् किम् उच्यते पश्यन्तु। नाम पुनः अवान्तरपूर्वपक्षः, पुनः पठन्तु। ननु परमे व्योमन् इत्यादौ ङेर् लुकालुप्तत्वात् प्रत्ययलक्षणाभावात् नाम प्रत्ययलक्षणत्वमत्र न भवति इति कृत्वा कथं तत्र नङि सम्बुद्ध्योः इत्यस्य प्रवृत्तिः, नाम नङि सम्बुद्ध्योः इत्यस्य प्रवृत्तिः कुतः कथयति निषेधसामर्थ्यात् इति। मूले पश्यन्तु, निषेधसामर्थ्यात् प्रत्ययलक्षणम् इति, नाम नङि सम्बुद्ध्योः इत्यनेन निषेधः खलु उच्यमानः वर्तते। कस्य न लोपः प्रातिपदिकान्तस्य, तत्र ङि ग्रहणसामर्थ्यात् निषेधः उच्यमानः एव वर्तते। अतः तत्र परन्तु तस्मै निषेधाय तस्य निषेधस्य चारितार्थ्यं तदा खलु यदि तत्र न लोपः प्राप्तः भवति, एवं किल। तदेव कथयति नाम प्रत्ययलक्षणाभावात् ङि प्रत्ययः एव परतः नास्ति, अतः न लोपः एव न प्राप्नोति, अतः तत्र न लोपः नाम स्वादिषु सर्वनामस्थाने इति अभावे, अतः नङि सम्बुद्ध्योः इत्यस्य प्रवृत्तिरेव कथं, प्रवृत्तिरेव नास्ति यदि तर्हि अन्ततः ङि इति ग्रहणं व्यर्थं खलु इति पूर्वपक्षी नाङ्गीकुर्वन्नस्ति। इत्यतः अतः किमाह निषेधसामर्थ्यात् इति। मूले पश्यन्तु, निषेधसामर्थ्यात् प्रत्ययलक्षणं कथयति छन्दस्यपि ङिलुकि प्रत्ययलक्षणाभावे सति
वेदे अपि ङेः लुक् यदि स्यात् तर्हि प्रत्ययलक्षणाभावे सति, नाम प्रत्ययलक्षणस्य तत्र अभावात् नङिसम्बुद्ध्योः इत्यप्रवृत्तौ, नङिसम्बुद्ध्योः इत्यस्य यदि प्रवृत्तिरेव न स्यात् तद्वैयर्थ्यादिति भावः। अतः तस्य वैयर्थ्यमेव स्यात्। कस्य? ङि इति ग्रहणस्य। सूत्रे ङि इत्यस्य ग्रहणस्य सूत्रां वैयर्थ्यमेव स्यात्। अतः निषेधसामर्थ्यात् तत्र ज्ञायते यत् तत्र प्रत्ययलक्षणत्वेन ङि आश्रीयते इति। एवं खलु? परन्तु पुनः अत्र अग्रे कश्चन पक्षः उत्थाप्यते। ननु यदि छन्दसि परमे व्योमन् इत्यादौ ङेर्लुका लुप्तत्वे अपि प्रत्ययलक्षणमाश्रित्य नङिसम्बुद्ध्योः इत्यस्य प्रवृत्तिरभ्युपगम्यते। एवं किल? नाम प्रत्ययलक्षणम् आश्रित्य, नाम प्रत्ययलक्षणम् अत्र भवत्येव। ङेः लुकालुप्तत्वे सत्यपि प्रत्ययलक्षणं भवत्येव। अतः नङिसम्बुद्ध्योः इत्यत्र ङिग्रहणस्य चारितार्थ्यम् अथवा प्रयोजनं क्वचित् तु अस्ति एव, वेदे तु अस्ति एव इति प्रवृत्तिः यदि अभ्युपगम्यते, इत्यस्य प्रवृत्तिरभ्युपगम्यते, तर्हि कथयति? नाम यदि तथा भवता उच्यते तर्हि चर्मणितिलाः अस्य चर्मतिलः, ब्रह्मणिनिष्ठा अस्य ब्रह्मनिष्ठा इत्यत्र समासे ङिलुकः प्रत्ययलक्षणमाश्रित्य नङिसम्बुद्ध्योः इति नकारस्य नलोपनिषेधः स्यात्। एवं खलु? इति कश्चन विचारः अत्र। नाम यदि वेदे भवता तथा उच्यमानं वर्तते तर्हि समासे अपि तथा कुर्मः। चर्मणि तिला अस्य, चर्मणि तिलाः अस्य, तिलाः भवन्ति खलु कृष्णवर्णीयाः, देहे जायन्ते। तर्हि तत्र चर्मन् ङि तिल जस् एवम् अलौकिकविग्रहः भवति। व्यधिकरणबहुव्रीहिसमासः अत्र भवति। प्रातिपदिकसंज्ञा सुब्लुक्, ततः चर्मन् तिल इति स्थितिः लभ्यते। तदनन्तरं वस्तुतः नकारस्य लोपं कुर्मः, चर्मतिल अन्यपदार्थप्रधानत्वात् एकवचने चर्मतिलः इति प्रयोगः भवति। एवं खलु? एवमेव ब्रह्मणिनिष्ठा अस्य इति ब्रह्मनिष्ठः, तत्रापि ब्रह्मन् इति नकारान्तं पूर्वपदं भवति बहुव्रीहौ, निष्ठा इति उत्तरपदं भवति। पश्चात् तस्य गोस्त्रीयोरुपसर्जनस्य इत्यनेन ह्रस्वत्वं लभ्यते। निष्ठ इति निष्पन्ने पदे श्रवणं भवति, ब्रह्मनिष्ठ इति। तर्हि अत्र उभयत्रापि पूर्वपदं यद् वर्तते तन्नकारान्तत्वं भजते। किञ्च उभाभ्यामपि ङि इति प्रत्ययस्य लुक् कृतः भवति सुपोधातु प्रातिपदिकयोः इत्यनेन। यतः उभयत्रापि विग्रहे सप्तम्यन्ततया एव श्रवणम् अत्र जायमानं वर्तते। चर्मणि, ब्रह्मणि, तर्हि चर्मन् ङि, ब्रह्मन् ङि, तर्हि तत्र एषा विप्रतिपत्तिः प्रकट्यमाना वर्तते। कथयति? नाम तर्हि चर्मणि तिला अस्य चर्मतिलः, ब्रह्मणि निष्ठा अस्य ब्रह्मनिष्ठः इत्यत्रापि समासे, नाम अत्रापि समासे ङिलुकः प्रत्ययलक्षणमाश्रित्य, नाम ङिलुक् यः वर्तते तस्य प्रत्ययलक्षणमाश्रित्य, यथा भवता वेदे प्रत्ययलक्षणत्वम् आश्रीयमाणं वर्तते परमे व्योमन्, तद्वदत्रापि आश्रीयताम्। लुका लुप्ते सति वानवः, तद्वदत्रापि आश्रीयताम्। लुकालुप्ते सति ङिग्रहणसामर्थ्यात् लुकालुप्ते सत्यपि ङिग्रहणसामर्थ्यात् प्रत्ययलक्षणं भवति, तद्वदत्रापि प्रत्ययलक्षणत्वं भवतु
एवं खलु कथयति प्रत्ययलक्षणमाश्रित्य नङि सम्बुद्ध्योः इति नकारस्य लोपनिषेधः स्यात्। तस्मात् अत्रापि नङि सम्बुद्ध्योः ङि प्रत्यये परतः अयं यः नकारः वर्तते तस्य नकारस्य यः लोपः न लोपः प्रातिपदिकान्तस्य इत्यनेन अस्माभिः क्रियते सः न स्यात्। तर्हि चर्मतिलः इति उदाहरणम् इति प्रयोगः भविष्यति खलु, न भविष्यति वा? न सुतरां चर्मन्तिलः इति भविष्यति। एवं ब्रह्मनिष्ठः इति प्रयोगः भविष्यति वा? न ब्रह्मन्निष्ठः इति अनिष्टं रूपं भविष्यति। एवं खलु नङि सम्बुद्ध्यते नकारस्य लोपनिषेधः स्यात् इत्यत आह किमाह ङा उत्तर अग्रे वार्तिकम् अस्ति, अत एव अग्रे वार्तिकम् उपन्यस्यमानं वर्तते। एकस्य ङि ग्रहणस्य तत्र प्रयोजनं पुरस्कृत्य अथवा ङि ग्रहणं यद् वर्तते तस्य सार्थक्यं प्रतिपादयितुम् इदानीं चर्मतिलाः ब्रह्मनिष्ठाः इत्यादीनां प्रयोगाणां साधनाय वार्तिककारः अथवा वार्तिकेन एतेन कश्चन यत्नः तत्र प्रदर्श्यमानः वर्तते। वचनमेव वर्तते वार्तिकं किं ङा उत्तरपदे प्रतिषेधो वक्तव्यः इत्यस्ति। ङौ उत्तरपदे, ङौ इति सप्तम्यन्तं पदं भवति, ङि इत्यस्य जानीमः एव। उत्तरपदे इत्यपि तत्र सप्तम्यन्तं पदं भवति। प्रतिषेधः इति प्रथमान्तं भवति पदं, वक्तव्यः इत्यपि तत्र प्रथमान्तं पदं भवति। कोऽर्थः वार्तिकस्य कथयति उत्तरपदे परतः यः ङिः तस्मिन् परे नाम उत्तरपदे नाम उत्तरपदं यस्मात् परतः भवति, यथा ब्रह्मन् ङि निष्ठा सु, एवमेव चर्मन् ङि तिलजस्। प्रकृते तदेव उत्तरपदे परतः यः ङिः तस्मिन् परे नाम सः यदा परतः भवति तदा नङि सम्बुद्ध्योः इति निषेधस्य प्रतिषेधः वक्तव्यः। नाम तेन तत्रापि नकारलोपस्य प्रतिषेधः वक्तव्यः खलु। कथयति एवञ्च चर्मतिल इत्यत्र उपपदे परतः नङि सम्बुद्ध्योः इति प्रतिषेधः भावात् नकारस्य लोपः निर्बाधः इति भावः। किमुक्तम्? आदौ विप्रतिपत्तिः प्रकट्यमाना आसीत् खलु। नाम उत्तरपदे परतः यः ङिः तस्मिन् परे नङि सम्बुद्ध्योः इति निषेधस्य प्रतिषेधो वक्तव्यः। ओ सम्यक् विप्रतिपत्तिः न, समाधानम् अस्ति। विप्रतिपत्तिः तु का आसीत्? नाम नकारश्रवणं स्यात् यथा भवान् परमे व्योमन् इत्यत्र कथयन् वर्तते तद्वत् चर्मणितिलः ब्रह्मनिष्ठः इत्यत्रापि नकारस्य लोपः न स्यात्, तस्य श्रवणं स्यात्। परन्तु तादृशः ङि प्रत्ययः नकारान्तात् विहितः, यस्मात् ङि प्रत्ययात् परतः किञ्चन पदम् उत्तरपदं भवतु, समासे विद्यमानं यद् उत्तरपदं तद् भवतु। यदा तदा तत्र न लोपः तदा नङि सम्बुद्ध्योः इति निषेधस्य प्रतिषेधः वक्तव्यः। नाम निषेधः नाम कः, कोऽर्थः? अर्थात् प्रवृत्तिः। नङि सम्बुद्ध्योः इत्यनेन नकारस्य निषेधः उच्यते, परन्तु तस्य निषेधस्यापि निषेधः अत्र वक्तव्यः इति भावः। आम्, तर्हि अयं सिद्धान्तः आयाति एव कः? एवञ्च चर्मतिल इत्यत्र उत्तरपदे परतः चर्मन् ङि ततः अपि परतः तिल इति उत्तरपदत्वेन विराजते। नङि सम्बुद्ध्योः इति निषेधः भावात्, नाम तस्य निषेधस्य अत्र प्रवृत्तिरेव न भवति इति कृत्वा नकारस्य लोपः निर्बाधः इति भावः। नाम अत्र यः नकारः वर्तते तस्य लोपः निर्बाधः, निर्गता बाधा यस्य अथवा यस्मात् खलु निर्बाधः इति भावः इति अस्य वार्तिकस्य तत्र
प्रयोजनम् अथवा अर्थः भवति इति। एवं खलु इति तदेव मूले अयं विषयः सर्वोऽपि उक्तः वर्तते। भवन्तः पश्यन्तु, न उत्तरपदे प्रतिषेधो वक्तव्यः, न विषये उत्तरपदे परे न सम्बुद्ध्योः इत्यस्य निषेधो वाच्यः इत्यर्थः, चर्मणि तिला अस्य चर्मतिलः ब्रह्मणि निष्ठः इति मूलस्य विषयः सर्वोऽपि अत्र उक्तः भवति। परन्तु कथम् अत्र पक्षाः स्थापनीयाः, कथं पूर्वपक्षम् उद्भाव्य तद् विज्ञाय सुष्ठुतया ज्ञात्वा ततः परं तस्य निरासार्थं यत्नः, तत्सर्वं तु अवधानेन सर्वत्रापि शास्त्रे बुद्धौ स्थापनीयम् एव भवति। समीचीनम् इति अयं कश्चन विशेषः अत्र भवति। अग्रे उच्यते, भाष्ये तु नाम इदानीं केचन विचाराः तत्र मूले अनुक्ताः, परन्तु प्रकृतविचारसम्बद्धाः, नाम ये विचाराः सद्यः एव अस्माभिः कृताः तद्विचारसम्बद्धाः केचन विचाराः तत्र उपस्थाप्यमानाः वर्तन्ते। यथाशक्ति तानपि शृणुमः, शक्यं यदि तर्हि अवगमनाय यत्नं कुर्मः, अन्यथा श्रुत्वा वयं बुद्धौ अवधारयामः। तत्र कथयति, भाष्ये तु छन्दसि परमे व्योमन् इत्यत्र अयस्मयादीनि छन्दसि इति भत्वात्, तेन तु परमे व्योमन्, व्योमन् इत्यत्र ङि प्रत्यये परतः व्योमन् इत्यस्य तत्र अयस्मयादीनि छन्दसि इत्यनेन एव तत्र भत्वम् उच्यते। भत्वात् पदत्वाभावात्, नाम तत्र पदत्वं न भवति। भत्वं यदि प्रवृत्तम् अथवा प्रवर्तते तर्हि भत्वं तु न भवत्येव। पदत्वाभावात् नकारलोपस्य अप्रसक्तेः, नाम नकारलोपः तत्र न प्रवर्तते तर्हि ङौ प्रतिषेधः न कर्तव्यः। ङौ नाम सूत्रे ङि सम्बुद्ध्यो इत्यत्र ङि इति न वक्तव्यमेव, ङौ प्रतिषेधो न कर्तव्यः इति ङिग्रहणं प्रत्याख्यातं। तत्र तु ङिग्रहणस्य प्रत्याख्यानमेव कृतं वर्तते। प्रकृते दीक्षितेन कश्चन यत्नः कृतः, दीक्षितेनापि यत्नः यः कृतः सः अपि कदाचित् भाष्ये पूर्वपक्षत्वेन विचारः उपस्थापितः स्यात्, परन्तु भाष्ये अन्ततः तु ङिग्रहणं प्रत्याख्यातमेव वर्तते, तस्य खण्डनमेव कृतं वर्तते, अपेक्षा नास्ति। प्रकारान्तरेणापि छान्दसाः प्रयोगाः सरलतयैव अस्माभिः साधयितुं शक्याः इति। सम्यक् अग्रे कथयन्ति, कञ्चन विशिष्टं विचारं कृतवान् अस्ति व्याख्याता। कथयति, कदाचित् उदग्रन्थे अपि अयं विचारः भवितुमर्हति, तथापि अयं यदि उद्धरणं दास्यति तर्हि द्रक्ष्यामः, अन्यथा व्याख्यातुः एव इतः परं क्रियमाणः विचारः इति चिन्तनीयम्। अथवा बहुत्र स्थले एषः मूलग्रन्थस्य उद्धरणं नापि ददाति, कदाचित् आवश्यकं नास्ति इति कृत्वा न दद्यात्, परन्तु इदमस्ति निश्चप्रचमस्ति। बहुत्रापि नागेशस्य पङ्क्तयः तथैव लिखति यथा सः लिखितवान् भवति, परन्तु उद्धरणं न ददाति। बहुत्र तु कथयति, बहुत्र कृतज्ञतापूर्वकं कथयति, इति शब्देन्दुशेखरे स्थितम् इति, मनोरमायां स्थितम् इति, तत्र स्थितम् इति, तत्र स्थितम् इत्यादिकं। परन्तु यत्र न लिखति, यत्र तस्य नाम मूलग्रन्थस्य उद्धरणं न ददाति, तत्रापि अस्माभिः चिन्तनीयम्, आम् एषा व्याख्या कथञ्चित् लघुशब्देन्दुशेखरव्याख्यानुसारिणी अस्ति एव, अतः निश्चयेन तत्रत्यः अयं विचारः स्यात्, अथवा स्वयम् अस्य व्याख्यातुः अपि अयं विचारः भवितुमर्हति। तत्रत्यः अस्ति वा न वा इति एतदर्थं तर्हि अस्माभिः तत् स्थलं गत्वा शेखरग्रन्थः एव भवति द्रष्टव्यः। समीचीनम्।
कथयति भाष्ये तु अस्तु एतत् जातम् आं न च इत्यतः पश्यामः। पूर्वपक्षी इदानीं पुनः ङी ग्रहणस्य प्रयोजनं वक्तुकामः, अतः तस्य कृते उच्यते न च राजनी इत्यत्र लोके राजनी इव आचरति इत्यर्थे, क्षन्तव्यः, राजनी इति नास्ति, राजन्यति क्रियापदं वर्तते। न च राजन्यति इत्यत्र लोके राजनी इव आचरति, विग्रहः कथमस्ति नाम राजन्यति इत्यस्य अर्थः कथं कृतः वर्तते तत्र अवधानं कुर्वन्तु। राजनी इव आचरति इति नाम कश्चन यथा राज्ञः सविधे गत्वा आचरणं करोति तद्वत् अयमपि आचरणं कुर्वन्नस्ति इति सप्तम्यन्तं वर्तते विग्रहे राजनि इव। कथयति राजनि इव आचरति इत्यर्थे अधिकरणाच्च इति क्यचि नामधातुः अत्र वर्तते, क्यजन्तः नामधातुः, सुब्धातुः वा अथवा सुबन्तधातुर्वा, सम्यक् कथयति अधिकरणाच्च इति क्यचि, अधिकरणाच्च इति क्यचि सनाद्यन्ताधातवः इति धात्ववयवत्वात् सुपोधातुप्रातिपदिके इति ङेर् लुकि अर्थात् राजनि इति सप्तम्यन्तात् खलु अयं क्यच्, तर्हि राजन् ङी क्यच्, क्यचः य अवशिष्यते। अस्य नाम क्यच् सनादिप्रत्ययः भवति, अतः क्यजन्तस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। ततः सुपोधातुप्रातिपदिकयोः इत्यनेन ङेर् लुकि नाम मध्ये ङि प्रत्ययः यः वर्तते तस्य लुक् भवति। किमायातं राजन् य, क्यचः य अवशिष्यते। तदेव कथयति राजन्य इत्यस्मात् तिपि नाम राजन्य इत्यस्मात् तिप्रत्ययः क्रियते। तदेव विकरणप्रत्ययः शप् पररूपादिकम् अपि अत्र भवति, राजन्यति इति रूपं सिद्धं भवति। तदेव कथयति राजन्यति इत्यत्र अपि अन्तर्वर्तिविभक्त्या नाम अन्तर्वर्तिविभक्ति अत्र का लुप्ता ङी खलु, तस्याः लुक् खलु विहितः। कथयति अन्तर्वर्तिविभक्त्या पदत्वम् आश्रित्य नाम पदत्वं सम्प्राप्य नकारस्य लोपप्राप्तौ नाम नकारस्य लोपप्राप्तिः अत्र भवति, तन्निषेधार्थं नाम सः नकारस्य लोपः अत्र न प्रवर्तेत एतदर्थं ङीग्रहणस्य आवश्यकत्वात् नाम ङीग्रहणम् अपेक्षितमेव वर्तते। ङीग्रहणस्य आवश्यकत्वात् तत्प्रत्याख्यानभाष्यम् अनुपपन्नम् इति वाच्यम्। अतः ङीग्रहणस्य प्रत्याख्यानं यद् भाष्ये कृतं वर्तते तत् नोपपद्यते। तादृशं तत्र प्रत्याख्यानं भाष्यकारेण विचिन्त्य न कृतं, विचिन्त्य कर्तव्यमासीत्। यथा अत्र ङीग्रहणस्य प्रयोजनं वर्तते राजन्यति इत्यत्र, परन्तु इति न वक्तव्यं त्वया। कुतः कथयति एतद् भाष्यप्रामाण्यादेव नाम प्रकृते नाम ङीग्रहणस्य प्रत्याख्यानपरकं यद् भाष्यं वर्तते तत् प्रामाण्यमादाय एव राजनि इव आचरति इत्यर्थे राजनि इव आचरणं करोति इत्यस्मिन् अर्थे अधिकरणाच्च इति क्यचः अधिकरणाच्च इत्यनेन सूत्रेण यः क्यच् प्रत्ययः विधीयते तस्य अनभिधानाभ्युपगमात् नाम तेषाम् अभिधानमेव न भवति। एतादृशाः प्रयोगाः सप्तम्यन्ततया विगृह्य सप्तम्यन्तर्थे सप्तम्यन्ते अर्थे प्रयुक्ताः एव न सन्ति, तेषाम् अभिधानं नास्ति, प्रयोगाः ते न सन्ति एव। कथयति अभ्युपगमात् इत्यलम्, अलम् एतावता विचारेण। अतः भाष्यम् अतिक्राम्य भाष्यम् उल्लङ्घ्य तु वयं सुतरां गन्तुं न शक्नुमः। भाष्यकारेण ङीग्रहणस्य प्रत्याख्यानं कृतं चेत् कृतं। तर्हि राजन्यति इत्यादिषु यदि भवान् वदति राजनि इव आचरति इत्यस्मिन् अर्थे तत्र ङीग्रहणं सार्थक्यं भजते, तस्य प्रयोजनं वर्तते इति यदि भवान् कथयति तर्हि तत्तु अस्माभिः अङ्गीकर्तुं नैव शक्यते। तादृशानां प्रयोगाणाम् अभिधानमेव न भवति इत्येव तत्र अस्माभिः अङ्गीकर्तव्यं भवति
एवं खलु यतः यथोत्तरं मुनीनां प्रामाण्यम् इत्यपि कथयन्ति कैयटादयः। उत्तरतः यथा यथा मुनिः अस्माकं पुरतः उपतिष्ठते तस्य प्रामाण्यम् अथवा सन्देहेषु सत्सु उत्तरतः विद्यमानः यः मुनिः तस्य वचनम् अस्माभिः प्रामाण्येन स्वीक्रियते इति भावः। समीचीनम् इति कश्चन विचारः अत्र वर्तते। इदानीम् अग्रे के विचाराः अत्र सन्ति तानपि वयं पश्यामः सकृत्। अग्रे कथयति व्याख्याता राजानम् इत्यादौ सुटि परन्तु एतावता किमायातम्? तत्र सम्बोधनसहिता प्रथमाविभक्तिः अपि सम्पन्ना। वस्तुतः प्रथमाविभक्तेः एकवचनमेव एतावता अस्माभिः साधितं। प्रथमायां सम्बोधनप्रथमायां च राजा इति हे राजन् इति च एतावता लब्धं वर्तते। मध्ये ङीग्रहणस्य चारितार्थ्यम् अस्माभिः तत्र प्रतिपादितं। ततः तत्र द्विवचने राजानम् इति भवति। तदेव कथयन्नस्ति राजानम् इत्यादौ सुटि सर्वनामस्थाने च सम्बुद्धौ इति दीर्घः। एवं खलु वस्तुतः प्रथमाविभक्तेः द्विवचनमपि अस्ति खलु राजन् औ तत्रापि सर्वनामस्थाने च सम्बुद्धौ इत्यनेन दीर्घः वक्तव्यः। अतः राजान् औ मेलनेन राजानौ इति रूपं तत्रापि सिद्धं भवति। बहुवचने तत्र प्रकृते प्रयोगः राजानः इति भवति। सम्यक् तत्र राजन् जसः अस् इति अवशिष्यते। अतः राजन् अस् इत्यवस्थायां तत्र तदेव सर्वनामस्थाने च सम्बुद्धौ इत्यनेन सूत्रेण तत्र उपधः दीर्घः भवति। राजान् अस् इत्यवस्थायां राजान्नस् सस्यऋत्वविसर्गे सति पुनः राजानः इति प्रयोगः प्रथमाविभक्तेः बहुवचने सिद्धः भवति। द्वितीयाविभक्तेः एकवचनस्य एषः चर्चां कुर्वन्नस्ति। एवं किल मूले तावत् राजानौ राजानः इदं रूपद्वयमपि दत्तं वर्तते। सत्यं सत्यं यच्च अस्माभिः साधितमेव। कथयति राजानम् इत्यादौ सुटि सर्वनामस्थाने इति दीर्घः। नाम तदेव द्वितीयाविभक्तेः एकवचने अपि तत्र राजन् अम् अत्रापि उपधः दीर्घः राजान् अम् राजानम् इति रूपं सिद्धं भवति। द्विवचने प्रथमाविभक्तेः द्विवचनवदेव रूपं तत्र राजानौ इति रूपं भवति। बहुवचने कथयति शशिविशेषमाः। नाम बहुवचने तु अस्ति तत्र कश्चन विशेषः। सः च विशेषः अस्माभिः अत्र पठनीयः वर्तते अधुना। किमाह विशेषं कं विशेषमाह इति चेत् अल्लोपो नः इत्यस्ति खलु। तत्र मूले उक्तमेव अल्लोपो नः। कथयति नाम स्थितिः का भवति? राजन् शसः अस् अवशिष्यते। राजन् अस् कथयति इति स्थिते श्चुत्वम्। आदौ किं कथयति? अनेन सूत्रेण जकारात् अकारस्य लोपः इत्यर्थः। यूष्णः इत्यत्र यथा अस्माभिः कृतः खलु लोपः तद्वद् अत्रापि। अतः राज न अस् इति स्थितिः। कथयति राजन् अस् इति स्थिते एषा स्थितिः सम्यक् लेखनीया। राजन् अस् इति लिखितवान् अस्ति खलु तत्र जकारात् परतः अकारः नास्ति। भवतां टीकायां यदि सम्यक् अस्ति तर्हि तु सम्यक् अस्ति। परन्तु तत्र
जकारात् परतः यः अकारः अस्ति तस्य लोपः कर्तव्यः। यतः तस्य लोपो न इत्यनेन लोपानन्तरं या स्थितिः भवति सा स्थितिः अस्माभिः विचार्यमाणा वर्तते। कथयति राज न अस् इति स्थिते श्चुत्वम् इति, अर्थात् श्चुत्वं भवति इति भावः। कथयति ततश्च नकारस्य ञकारे राज्ञः इति सिद्धम्। स्तोश्चुनाश्चुः राज न श्चुः कः वर्तते, जकारः वर्तते। तद्योगे स्तुः यः वर्तते कः वर्तते, नकारः वर्तते। तस्य स्थाने ञ इति वर्णः आगच्छति। अतः जयोः संयोगे ज्ञ इति भवति। वनव कथयति ततश्च नकारस्य ञकारे राज्ञः इति सिद्धं, नाम इति रूपं सिद्धं भवति इति भावः। जयोः संयोगे ज्ञः इति वर्णः भवति। व्यञ्जनद्वयं तत्र वर्तते। वस्तुतः आहत्य त्रीणि वर्णानि भवन्ति, त्रयः वर्णाः भवन्ति यदि अकारमपि स्वीकुर्मः। तद्विषये अग्रे कथयिष्यति, परन्तु ततः पूर्वं कश्चन पक्षः, केचन विचाराः अत्र इतोपि सन्ति उपस्थाप्यमानाः, ये च अस्माभिः वर्तन्ते पठनीयाः। समीचीनं। कथयति ननु अचः परस्मिन् इत्यल्लोपस्य पूर्वस्मादपि विधौ, अल्लोपः केन कृतः आदौ इति स्मर्तव्यम्, अथवा बुद्धौ स्थापनीयं। किम् अल्लोपो नः, कस्य अकारस्य लोपः कृतः, राजन् इत्यत्र जकारात् परतः विद्यमानः यः अकारः तस्य लोपः कृतः। कथयति अचः परस्मिन् पूर्वविधौ इत्यल्लोपस्य पूर्वस्मादपि विधौ स्थानिवत्वात् कथमिह श्चुत्वं परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति एकः पक्षः। अपरः पक्षः पूर्वस्मादपि विधौ स्थानिवद्भावः भवति इति अस्माभिः तदेव यूषणः इति प्रयोगसाधनवेलायां भाष्ये पक्षान्तरं यद् अस्य सूत्रस्य अर्थविषये उक्तम् अस्ति तदपि तत्र दृष्टम् आसीत्। तं पक्षम् आश्रित्य कथयति स्थानिवत्वात्, नाम अकारस्य लोपः इति आदेशः उक्तः, सः लोपः, सः आदेशः स्थानिवद् भवति, नाम सः लोप इत्याख्यः यः आदेशः सः स्थानिवद् भवति इति भावः। स्थानिवद् भवति इति यदि अस्ति तर्हि तत्र अवत् भवति, तर्हि अकारेण व्यवधानं भवति। अकारेण व्यवधानं यदि भवति तर्हि श्चुत्वं कथं वा स्यात् इति आशङ्क्यते। एवं खलु स्थानिवत्वात् कथमिह श्चुत्वम् इत्यतः आह, नाम अतः कथयति। किं कथयति, न च अल्लोपस्य स्थानिवदिति मूले पश्यन्तु। न च अल्लोपः स्थानिवत्, व्याख्यात्रापि तथैव इङ्गितं कृतं। न च अल्लोपः स्थानिवत् कुतः इत्यतः, नाम स्थानिवद्भावं कुतः न प्राप्नोति। कथयति पूर्वत्रेति मूले पूर्वत्रा सिद्धे तन्निषेधात्। किं तद् चेत् व्याख्याता अग्रे कथयति पूर्वत्रा सिद्धे इति श्चुत्वे कर्तव्ये स्थानिवत्वनिषेधात् इत्यर्थः। पूर्वत्रा सिद्धेन स्थानिवत् इति पूर्वं पठितमस्ति खलु अस्माभिः, तद्विषये इदम् अत्र अस्ति उच्यमानम् इति भावः। पूर्वत्रा सिद्धे कार्ये कर्तव्ये तत्र स्थानिवद्भावो न भवति इति पूर्वं पठितमस्ति अस्माभिः अजन्ताधिकारे एव। अतः प्रकृते पूर्वत्रा सिद्धेन स्थानिवत् इति वार्तिक इत्यस्य वचनस्य प्रवृत्त्या अथवा इत्यस्य वार्तिकस्य प्रवृत्त्या स्थानिवद्भावः न भवति। अतः लोपः अत्र अकारवत् न भवति, लोपः अत्र अकारवत् न भवति इति कृत्वा श्चुत्वस्य बाधः न भवति। श्चुत्वं त्रैपादिकम्। अतः पूर्वत्रा सिद्धे तत्र
स्थानिवद्भावः न भवत्येव पूर्वत्रासिद्धेः प्रसङ्गे। एवं किल। अग्रे उच्यते ननु अल्लोपः भसंज्ञापेक्षः। इदानीम् अग्रे अन्ये विचाराः अत्र वर्तन्ते केचन, ते च विचाराः अस्माभिः द्रष्टव्याः वर्तन्ते, विचारणीयाः वर्तन्ते। कथयति ननु अल्लोपस्य भसंज्ञापेक्षः बहिर्भूतस्वादिप्रत्ययापेक्षः बहिरङ्गः। अल्लोपस्य इति न क्षन्तव्यः, अहमेव पङ्क्तिं सम्यक् न पठन्नस्मि, पुनः पठामि। ननु अल्लोपः भसंज्ञापेक्षः। अल्लोपोनः इत्यस्य सूत्रस्य अर्थं स्मरेयुः। भस्य एव अनः अकारस्य लोपः तेन क्रियते, एवं खलु तत्र उच्यते। अत्रापि राजन् शस् इत्यवस्थायां राजन् इत्यत्र नाम राजन् इत्यस्य भसंज्ञा अस्ति एव यस्य इत्यनेन, अतः तस्य यः अन् तस्य यः अकारः तस्य लोपः अत्र भवति इति अस्माभिः पूर्वं पठितमेव अस्ति खलु। तर्हि अत्र उच्यते ननु अल्लोपः। अपि च विशिष्टाः केचन विचाराः इदानीम् आरभ्यमाणाः वर्तन्ते अग्रे। अतः एतान् विचारान् नाम इदानीं यः पक्षः अत्र आरब्धः वर्तते तं पक्षं वयम् अत्र सम्यक्तया बुद्धौ स्थापयेम इति। अपि च इदमपि यः सद्यः एव विचारः अस्माभिः कृतः पूर्वत्रासिद्धेन स्थानेवत्, तत्रापि वयं जानीमः यत् तत्र अल्लोपो नः इति सपादसप्ताध्यायी भवति। षष्ठाध्यायस्य सः विषयः, चतुर्थपादस्य। समीचीनं। श्चुत्वविधिस्तु तत्र त्रिपाद्यां भवति, असिद्धकाण्डे वर्तते। अतः पूर्वत्रासिद्धे स्थानिवद्भावः न भवति इति विचारः सम्पन्नः वर्तते। परन्तु इदानीं तदेव अत्र पुनः अत्र केचन पूर्वपक्षाः तेषां च निराकरणानि अग्रे उच्यमानानि वर्तन्ते। केचन विषयाः नूतनाः अपि अथवा नूत्नाः अपि अत्र श्रोतुं लप्स्यन्ते। नूत्नं नूतनम् उभयथा अपि साधुप्रयोगः। नवीनं नवम् इति पर्यायशब्दः। अस्तु, कथयति ननु अल्लोपः भसंज्ञापेक्षः। नाम अल्लोपो नः इति यत् सूत्रं वर्तते तेन अतः यः लोपः क्रियते सः भसंज्ञायाः अपेक्षां करोति। कथयति बहिर्भूतस्वादिप्रत्ययापेक्षः भसंज्ञापेक्षः किं कथयति अल्लोपः भसंज्ञापेक्षः बहिर्भूतस्वादिप्रत्ययापेक्षः बहिरङ्गः। नाम भसंज्ञाम् अपेक्षते कः अल्लोपः, तथापि बहिर्भूताः स्वादिप्रत्ययाः ये वर्तन्ते, नाम स्वादिषु एव अजादयः अपेक्षिताः भवन्ति खलु। तत्रापि सर्वनामस्थानसंज्ञकभिन्नाः। बहिर्भूतस्वादिप्रत्ययापेक्षः बहिरङ्गः, नाम एषः बहिरङ्गः भवति। कः अल्लोपः, यः भसंज्ञापेक्षः वर्तते, यः भसंज्ञायाः अपेक्षां करोति। कथयति श्चुत्वं तु श्चुयोगमात्रापेक्षत्वात् अन्तरङ्गम्। एवं खलु। पश्यन्तु, एतेन प्रकारेणापि बहिरङ्गत्वम् अन्तरङ्गत्वं विज्ञायते। प्रातिपदिके एव यदि काश्चन अपेक्षाः यदि वर्तन्ते तर्हि तस्य अन्तरङ्गत्वमेव भवति। प्रातिपदिकात् बहिः काश्चन अपेक्षाः वर्तन्ते तर्हि तस्य विधेः यस्मै विधये तादृश्यः प्रातिपदिकात् बहिः अपेक्षाः यदि भवन्ति तर्हि सः विधिः बहिरङ्गः। यथा पश्यन्तु, पूर्वं किमुक्तं पुनः पश्यन्तु। ननु अल्लोपः भसंज्ञापेक्षः बहिर्भूतस्वादिप्रत्ययापेक्षः बहिरङ्गः। नाम राजन् इति प्रातिपदिकात् अपि बहिः तिष्ठन्ति ये स्वादयः अथवा यः स्वादिप्रत्ययः शसादिः कश्चन, तस्य अपेक्षां करोति कः अल्लोपः। अतः एषः बहिरङ्गः वर्तते।
वा न वा? श्चुत्वं तु श्चुयोगमात्रापेक्षत्वात् अन्तरङ्गं। तत्तु राजन् इत्यस्य अन्तः एव, पदस्य अन्तः एव श्चुयोगम् अपेक्षते। किं श्चुत्वम्? अतः श्चुत्वस्य अन्तरङ्गत्वं वर्तते। तर्हि एतावता किं ज्ञातम्? अल्लोपः बहिरङ्गः, श्चुत्वम् अन्तरङ्गम्, अर्थात् अल्लोपो न इति सूत्रं बहिरङ्गं, श्चुत्वं स्तोश्चुनाश्चुः इति अन्तरङ्गं। सम्यक्। तर्हि किम्? एतादृश अन्तरङ्गे अन्तरङ्गबहिरङ्गशास्त्रयोः उपस्थितयोः अस्माभिः किं पठितमस्ति पूर्वं? का परिभाषा प्रवर्तते? असिद्धं बहिरङ्गमन्तरङ्गे। तदेव कथयति। ततश्च असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया श्चुत्वे कर्तव्ये, एवं खलु? नाम अनया परिभाषया तत्र श्चुत्वं यदा कर्तव्यं भवति, एवं खलु? बहिरङ्गस्य अल्लोपस्य असिद्धत्वात्, तर्हि तु बहिरङ्गभूतः यः अल्लोपः वर्तते तस्य तु असिद्धत्वमेव भवति। अकारेण व्यवधानात् कथमिह श्चुत्वम् इत्यतः आह। तर्हि नाम अल्लोपः यदि असिद्धः एव वर्तते तर्हि तु अकारेण व्यवधानं भवत्येव खलु। अतः प्रकृते श्चुत्वं कथम् इति पूर्वपक्षः। इत्यतः आह नाम अतः कथयति। नापीति, मूले पश्यन्तु, नापि बहिरङ्गतया असिद्धः इति। नाम अल्लोपः यः वर्तते सः बहिरङ्गतया अपि असिद्धः वर्तते इति वक्तुं न शक्नुमः। पूर्वं तु उक्तं स्थानिवद्भावेन अकारः अत्र लब्धः भविष्यति, अतः तेन व्यवधानेन श्चुत्वं न भविष्यति। अतः स्थानिवद्भावं न प्राप्नोति इति पूर्वमुक्तं। परन्तु अन्या समस्या का? बहिरङ्गतया असिद्धः वर्तते, अतः नलोपस्य प्रवृत्तिरेव अत्र न भवति, अकारव्यवधानमत्र तिष्ठत्येव इति न वक्तव्यं। कुतः न वक्तव्यं? तत्र अग्रे कथ्यते यथोद्देशेति। मूले पश्यन्तु पङ्क्तिं, तस्याः पङ्क्तेः व्याख्या करिष्यते। कथयति यथोद्देशपक्षे षाष्ठीं परिभाषां प्रति श्चुत्वस्य असिद्धतया अन्तरङ्गाभावे परिभाषायाः अप्रवृत्तेः। एषा पङ्क्तिः इदानीम् अवगन्तव्या वर्तते। परन्तु एतावत्पर्यन्तं नाम असिद्धत्वात् नैव बहिरङ्गत्वात् कथम् अल्लोपो नः अत्र निवृत्तः भवति, कथम् अनयोः द्वयोः शास्त्रयोः तत्र अल्लोपो नः इत्यस्य बहिरङ्गत्वं, श्चुत्वम् इत्यस्य च अन्तरङ्गत्वं भवति इति अस्माभिः तत्र बुद्धौ स्थापनीयं भवति। पूर्वपक्षः सम्यक् अवधारणीयः, ततः उत्तरपक्षः अत्र अस्माभिः आश्रयिष्यते, अथवा उत्तरपक्षं श्रुत्वा अथवा मूले यत् समाधानं दत्तं वर्तते तत् श्रुत्वा अस्माभिः अत्र स्पष्टीकरणं प्राप्स्यते। किञ्च एतेन व्याजेन बहिरङ्गत्वम् एवमपि ज्ञायते, अन्तरङ्गत्वम् एवमपि ज्ञायते इति कश्चन प्रकारः अस्माभिः ज्ञातः। एतावता तु अल्पापेक्षम् अन्तरङ्गं, बह्वपेक्षं बहिरङ्गम् इति पठितम्। अन्यः अपि कश्चन प्रकारः तत्र ज्ञास्यते। तत्र कः नाम धातूपसर्गयोः कार्यम् अन्तरङ्गम् इत्यपि द्वित्रैः प्रकारैः अन्तरङ्गत्वं बहिरङ्गत्वं वा ज्ञायते। तद् कालक्रमेण अनुपदमेव स्फुटीभविष्यति। समीचीनं। मूले पङ्क्तिं पुनः पश्यन्तु। यथोद्देशपक्षे षाष्ठीं परिभाषां प्रति श्चुत्वस्य असिद्धतया अन्तरङ्गाभावे परिभाषायाः अप्रवृत्तेः इति पङ्क्तिः इदानीम् अवगन्तव्या वर्तते। कथयति व्याख्यातः। यथोद्देशं समुज्ञापरिभाषम् इत्येकः पक्षः। अस्मिन् विषये किञ्चित् पूर्वं चर्चितमस्ति व्याख्यासु एव। मूले तु अधुना चर्चा क्रियमाणा वर्तते। इति एकः पक्षः। अपरोऽपि पक्षः वर्तते।
यथोद्देशं संज्ञापरिभाषम् इति एकः पक्षः वर्तते, कार्यकालं संज्ञापरिभाषम् इति च अपरः पक्षः वर्तते। किमुत पक्षः? एतत् परिभाषाद्वयं वर्तते प्रसिद्धं व्याकरणशास्त्रे। यथोद्देशं संज्ञापरिभाषं, कार्यकालं संज्ञापरिभाषम्। परन्तु सद्यः अत्र यथोद्देशसंज्ञापरिभाषम् इति आदाय अस्माभिः चिन्तनं क्रियमाणं वर्तते। कार्यकालं संज्ञापरिभाषम् इति परिभाषामादाय अपि अत्र चिन्तनं करिष्यते। परिभाषिणीशेखरे तावत् एतत् परिभाषाद्वयमादाय महानेव विचारः कृतः भवति, यतः महान्ति कार्याणि एतत् परिभाषाद्वारा तत्र साध्यन्ते शास्त्रे। नाम अध्ययनस्य परिपाटीद्वयं वर्तते अध्यापनस्य वा। यथोद्देशपक्षः एकः, कार्यकालपक्षः एकः। तत्रापि संज्ञासूत्राणां विषये, परिभाषासूत्राणां विषये एतत् पक्षद्वयं वर्तते। अतः अत्र किञ्चित् भवद्भिः इदानीं विशेषः श्रोतव्यः वर्तते। अतः पूर्वपक्षः यः एतावता स्थापितः वर्तते, नाम अल्लोपो नः इत्यस्य प्रवृत्तिरेव न स्यात् बहिरङ्गतया असिद्धत्वात्, असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः उपस्थित्या तं पक्षं तु बुद्धौ स्थापयाम एव। परन्तु प्रकृते यः विचारः आरब्धः वर्तते तस्य विचारस्यापि स्पष्टीकरणं वयं प्राप्स्यामः। कथयति यथोद्देशं संज्ञापरिभाषमित्येकः पक्षः। एकः पक्षः नाम इति काचित् परिभाषा वर्तते भाष्यादिषु उक्ता। बोधयति, अर्थं बोधयति अस्याः परिभाषायाः। उद्देशाः उत्पत्तिप्रदेशाः। यथोद्देशम् इत्यस्य अर्थं कथयन् अस्ति। तत्रापि उद्देशशब्दः यः वर्तते तत्र तेन व्याकरणे कः अर्थः ग्राह्यः तद्बोधयन् अस्ति। उद्देशाः उत्पत्तिप्रदेशाः। कस्य उत्पत्तिः इति चेत् शब्दशास्त्रस्य चर्चा जायमाना अस्ति। तर्हि शब्दशास्त्रसम्बन्धी विधिः कश्चन अथवा विधानं किञ्चन नियमत्वेन वा परिभाषात्वेन वा संज्ञात्वेन वा कथञ्चित् वा कथयति। उत्पत्तिप्रदेशाः, प्रदेशः नाम स्थानविशेषः। यथा प्रथमाध्यायः द्वितीयाध्यायः तृतीयाध्यायः, तत्रापि तस्य द्वितीयः पादः प्रथमः पादः, त्रिपादी सपादसप्ताध्यायी इत्येवम् अष्टाध्याय्यां क्वापि विद्यमानः स्थानविशेषः अत्र प्रदेशः अथवा यथोद्देशशब्देन वाच्यः। उद्देशाः उत्पत्तिप्रदेशाः। तान् अनतिक्रम्य यथोद्देशं, यथा शक्तिम् अनतिक्रम्य यथाशक्ति इति अव्ययीभावसमासः भवति खलु। अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावाद्यया सम्प्रतिप्रादुर्भावपश्चात् यथा इत्यत्र एव एकः अर्थः भवति। यथार्थस्य तत्र कः पदार्थानतिवृत्त्यर्थः, स च समासेषु अस्माभिः विस्तरेण पठिष्यते। सम्यक्। तान् अनतिक्रम्य, तर्हि तदेव अहं सारल्याय तद् वदन्नासं। शक्तिम् अनतिक्रम्य यथाशक्ति। तर्हि प्रकृते अपि उत्पत्तिप्रदेशाः ये वर्तन्ते नाम उद्देशाः, तान् उद्देशान् अनतिक्रम्य यथोद्देशं नाम तेषाम् अतिक्रमणम् अकृत्वा इति भावः। तद् यथोद्देशम् इत्युच्यते। एवं किल। द्वितीयं पदं भवति वार्तिके संज्ञापरिभाषं। संज्ञाश्च परिभाषाश्च समाहारद्वन्द्वः आश्रीयते अत्र। संज्ञापरिभाषम् अर्थात् पाणिनीये अत्र संज्ञासूत्राणि परिभाषासूत्राणि च यानि वर्तन्ते तानि अत्र समाहारत्वेन उक्तानि वर्तन्ते। संज्ञापरिभाषम् एवं खलु। तत्संज्ञापरिभाषं यथोद्देशं भवति, यथोद्देशं प्रवर्तते इति कथयति। अग्रे कथयति यत्र प्रदेशे इत्यतः अत्र श्रोतव्यम् अपि च ज्ञातव्यम् अस्माभिः इतोपि वर्तते। यथोद्देशं संज्ञापरिभाषम् इत्यस्याः परिभाषायाः सामान्येन अर्थः अत्र ज्ञातव्यः वर्तते। कार्यकालं संज्ञापरिभाषम् इत्यपि अत्र चर्चयिष्यते।
अतः तत्सर्वं सविस्तरम् अस्माभिः अग्रिमे पाठे द्रष्टव्यं वर्तते। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुंलिङ्गप्रकरणस्यास्य अस्माकं क्रमे 16 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।